शर्मन्नं भक्तिमासीत् गहनं गभीरं न मृत्युरासीत् अमृतन्न तर्हि न रात्र्यान्न आसीत् प्रकेतः आनीतवातं स्वधया तदेकन् तस्मात् धान्यन्न परक्किञ्चनास तम आसीत् तमसा गूढमग्रे प्रकेतं सलिलं सर्वमाहितम् तुच्छेनाप्वपि हितं यदासीत् तपसस्तन्महिना जायतैकम् कामस्तदग्रे समवर्तताधिमनसोरेतः प्रथमं यदासीत् सतो बन्धुमसति निरविन्दन् हृदि प्रतीश्या कवयो मनीषा हिरष्टिनो विततो रश्मिरेषा मदस्विदासी दुपरिस्विदासी परस्तात् को अद्धावेदक इह प्रवोच कुत आजाता कुत इयं विसृष्टिः अर्वाग्देवा अस्य विसर्जनेनाथा को वे आबभूव इयं विसृष्टिर्यत आबभूव यदि वा दधे यदि वा न यो अस्याध्यक्षः परमेव्यो मनसो अङ्गवेद यदि वा न वेद